श्री महालक्ष्मीस्तव कवच पूजा। श्री गणेशाय नमः। नारद उवाच आविर्भूय हरिस्तस्मै किमस्तोत्रं कवचं ददौ। महालक्ष्म्याश्च लक्ष्मीशस्तन्मे ब्रूहि तपोधनं। नारायण उवाच पुष्करे च तपस्तप्त्वा वीरराम सुरेश्वरः आविर्बभूव तत्रैव क्लिष्टं दृष्ट्वा हरिः स्वयं। तमुवाच हृषीकेशो वरं वृणो यथेप्सितं। स च वव्रे वरं लक्ष्मी मीशस्तस्मै ददौ मुदा। वरं दत्त्वा हृषीकेशः प्रवक्तुमुपचक्रमे। हितं सत्यं च सारं च परिणाम सुखावहम्। मधुसूदन उवाच गृहाण कवचं शक्रं सर्वदुःखविनाशनं। परमेश्वर्यजनकं सर्वशत्रुविमर्दनं। ब्रह्मणे च पुरा दत्तं विष्टपे च जलप्लुते। यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुता यतः। सर्वैश्वर्यप्रदास्यास्य कवचस्य ऋषिर्विधिः। पंक्तिश्छन्दश्च सा देवी स्वयं पद्मालया वरा। सिद्धैश्वर्यसुखेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कंठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मीः कमला पातु लोचने। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसूर्गण्डयुग्मं स्कन्दं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ ह्रीं श्रीं पद्मलयायै स्वाहा वक्षः सदावतु। पातु श्रीर्मम कंकालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः। पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च विधिवत् कवचं धारयेत्तु यः। कंठे वा दक्षिणे बाहो स सर्वविजयी भवेत्। महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। तस्य च्छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीं च समन्दधीः। शतलक्षप्रजापेऽपि न मन्त्रः सिद्धिदायकः। नारायण उवाच दत्त्वा तस्मै च कवचं मन्त्रं वै षोडशाक्षरं। सन्तुष्टश्च जगन्नाथो जगतां हितकारणम्। ॐ ह्रीं श्रीं क्लीं नमो महालक्ष्म्यै स्वाहा। ददौ तस्मै च कृपया चेन्द्राय च महामुने। ध्यानं च सामवेदोक्तं गोपनीयं सुदुर्लभं। सिद्धैर्मुनीन्द्रैर्दुर्प्राप्यं ध्रुवं सिद्धिप्रदं शुभं। श्वेतचम्पकवर्णाभां शतचन्द्रसमप्रभां। वहनि शुद्धांशुकाधानां रत्नभूषणभूषिताम्। एषद्धास्य प्रसन्नास्यां भक्तानुग्रहकारिकां। कस्तूरी बिन्दुमध्यस्थं सिन्दूरं भूषणं तथा अमूल्यरत्नचितकुण्डलोज्ज्वलभूषणं। बिम्रते कबरे भारं मालती माल्यशोभितां। सहस्रदलपद्मस्थां स्वस्थां च सुमनोहरां। शान्तां च श्रीहरेः कान्तां
तां भजे जगतां प्रसूं ध्यानेनानेन देवेन्द्रो ध्यात्वा लक्ष्मीं मनोहरां भक्त्या सम्पूज्य तस्यै च चोपचारास्तु षोडशां स्तुत्वानेन स्तवेनेव वक्ष्यमाणेन वासवं नत्वा वरं गृहीत्वा च लविष्यसि च निर्वृतिं स्तवनं शृणु देवेन्द्र महालक्ष्म्या सुखप्रदं कथयामि सुगोप्यं च त्रिषु लोकेषु सुदुर्लभं। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमाः स्तोतुमीश्वराः बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छामयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्मनसोपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्याधिदेवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धन्यानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मानति कातरान् वयं त्वच्चरणां भोजे प्रपन्नाः शरणं गताः नमः शक्तिस्वरूपायै जगन्मात्रे नमो नमः ज्ञानदायै बुद्धिदायै सर्वदायै नमो नमः हरिभक्तिप्रदायिन्यै मुक्तिदायै नमो नमः सर्वज्ञायै सर्वदायै महालक्ष्म्यै नमो नमः कुपुत्राः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धयेभ्य इव मे हे मातर देहि दर्शनं कृपां कुरु कृपा सिन्धो त्वमस्मान् भक्तवत्सले इत्येवं कथितं वत्सं पद्मायाश्च शुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन इत्युक्त्वा श्रीहरिस्तं च तत्रैवान्तरधीयत देवो जगाम क्षीरोदं सुरः सार्धं तदाज्ञया श्रीगणेशाय नमः। नारद उवाच आविर्भूय हरिस्तस्मै किमस्तोत्रं कवचं ददौ महालक्ष्म्याश्च लक्ष्मीशस्तन्मे ब्रूहि तपोधनं नारायण उवाच पुष्करे च तपस्तप्त्वा वीरराम सुरेश्वरः आविर्बभूव तत्रैव क्लिष्टं दृष्ट्वा हरिः स्वयं तमुवाच हृषीकेशो वरं वृणु यथेप्सितं स च वव्रे वरं लक्ष्मी मीशस्तस्मै ददौ मुदा वरं दत्त्वा हृषीकेशः प्रवक्तुमुपचक्रमे हितं सत्यं च सारं च परिणामसुखावहं मधुसूदन उवाच गृहाण कवचं शक्रं सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं विष्टपे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः बभूवुर्मनवः सर्वे सर्वैश्वर्ययुता यतः सर्वैश्वर्यप्रदास्यास्य कवचस्य ऋषिर्विधिः पंक्तिश्छन्दश्च सा देवी स्वयं पद्मालया वरां सिद्धैश्वर्यसुखेष्वेव विनियोगः प्रकीर्तितः यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत् मस्तकं पातु मे पद्मा कंठं पातु हरिप्रिया
नासिकां पातु मे लक्ष्मीः कमला पातु लोचने केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसूर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु ॐ ह्रीं श्रीं पद्मलयायै स्वाहा वक्षः सदावतु पातु श्रीर्मम कंकालं बाहुयुग्मं च ते नमः ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे संततं चिरम् ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम् ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं गुरुमभ्यर्च विधिवत् कवचं धारयेत्तु यः कंठे वा दक्षिणे बाहो स सर्वविजयी भवेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन तस्य च्छायेव सततं सा च जन्मनि जन्मनि इदं कवचमज्ञात्वा भजे लक्ष्मीं च समन्दधीः शतलक्षप्रजापेऽपि न मन्त्रः सिद्धिदायकः नारायण उवाच दत्त्वा तस्मै च कवचं मन्त्रं वै षोडशाक्षरं सन्तुष्टश्च जगन्नाथो जगतां हितकारणम् ॐ ह्रीं श्रीं क्लीं नमो महालक्ष्म्यै स्वाहा ददौ तस्मै च कृपया चेन्द्राय च महामुने ध्यानं च सामवेदोक्तं गोपनीयं सुदुर्लभं सिद्धैर्मुनीन्द्रैर्दुर्प्राप्यं ध्रुवं सिद्धिप्रदं शुभं श्वेतचम्पकवर्णाभां शतचन्द्रसमप्रभां वहनि शुद्धांशुकाधानां रत्नभूषणभूषिताम् एषद्धास्य प्रसन्नास्यां भक्तानुग्रहकारिकां कस्तूरी बिन्दुमध्यस्थं सिन्दूरं भूषणं तथा अमूल्यरत्नचितकुण्डलोज्ज्वलभूषणं बिम्रते कबरीभारं मालती माल्यशोभितां सहस्रदलपद्मस्थां स्वस्थां च सुमनोहरां शान्तां च श्रीहरेः कान्तां तां भजे जगतां प्रसूं ध्यानेनानेन देवीन्द्रो ध्यात्वा लक्ष्मीं मनोहरां भक्त्या सम्पूज्य तस्यै च चोपचारास्तु षोडशं स्तुत्वानेन स्तवेनैव वक्ष्यमाणेन वासवं नत्वा वरं गृहीत्वा च लविष्यसि च निर्वृतिं स्तवनं शृणु देवीन्द्र महालक्ष्म्या सुखप्रदं कथयामि सुगोप्यं च त्रिषु लोकेषु सुदुर्लभं नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमाः स्तोतुमीश्वराः बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छामयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्मनसोपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्याधिदेवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धन्यानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मानतिकातरान् वयं त्वच्चरणाम्भोजे प्रपन्नः शरणं गताः नमः शक्तिस्वरूपायै जगन्मात्रे नमो नमः ज्ञानदायै बुद्धिदायै सर्वदायै नमो नमः
हरिभक्तिप्रदायिन्ये मुक्तिदायै नमो नमः। सर्वज्ञायै सर्वदायै महालक्ष्म्यै नमो नमः। कुपुत्राः कुत्रचित् सन्ति न कुत्रापि कुमातरः। कुत्र माता पुत्रदोषं तं विहाय च गच्छति। स्तनन्धयेभ्य इव मे हे मातर देहि दर्शनं। कृपां कुरु कृपा सिन्धो त्वमस्मान् भक्तवत्सले। इत्येवं कथितं वत्स पद्मायाश्च शुभावहं। सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम्। इदं स्तोत्रं महापुण्यं पूजा काले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। इत्युक्त्वा श्रीहरिस्तं च तत्रैवान्तरधीयत। देवो जगाम क्षीरोदं सुरः सार्धं तदाज्ञया। श्रीगणेशाय नमः। नारद उवाच आविर्भूय हरिस्तस्मै किमस्तोत्रं कवचं ददौ। महालक्ष्म्याश्च लक्ष्मीशस्तन्मे ब्रूहि तपोधनं। नारायण उवाच पुष्करे च तपस्तप्त्वा वीरराम सुरेश्वरः। आविर्बभूव तत्रैव क्लिष्टं दृष्ट्वा हरिः स्वयं। तमुवाच हृषीकेशो वरं वृणु यथेप्सितं। स च वव्रे वरं लक्ष्मी मीशस्तस्मै ददौ मुदा। वरं दत्त्वा हृषीकेशः प्रवक्तुमुपचक्रमे। हितं सत्यं च सारं च परिणाम सुखावहं। मधुसूदन उवाच गृहाण कवचं शक्रं सर्वदुःखविनाशनं। परमेश्वर्यजनकं सर्वशत्रुविमर्दनं। ब्रह्मणे च पुरा दत्तं विष्टपे च जलप्लुते। यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुता यतः। सर्वैश्वर्यप्रदास्यास्य कवचस्य ऋषिर्विधिः। पंक्तिश्छन्दश्च सा देवी स्वयं पद्मालया वरा। सिद्धैश्वर्यसुखेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कंठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मीः कमला पातु लोचने। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसूर्गण्डयुग्मं स्कन्दं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ ह्रीं श्रीं पद्मलयायै स्वाहा वक्षः सदावतु। पातु श्रीर्मम कंकालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः। पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च विधिवत् कवचं धारयेत्तु यः। कंठे वा दक्षिणे बाहो स सर्वविजयी भवेत्। महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीं च समन्दधीः। शतलक्षप्रजापेऽपि न मन्त्रः सिद्धिदायकः। नारायण उवाच दत्त्वा तस्मै च कवचं मन्त्रं वै षोडशाक्षरं। सन्तुष्टश्च जगन्नाथो जगतां हितकारणम्।
ॐ ह्रीं श्रीं क्लीं नमो महालक्ष्म्यै स्वाहा। ददौ तस्मै च कृपया चेन्द्राय च महामुने। ध्यानं च सामवेदोक्तं गोपनीयं सुदुर्लभं। सिद्धैर्मुनीन्द्रैर्दुर्प्राप्यं ध्रुवं सिद्धिप्रदं शुभं। श्वेतचम्पकवर्णाभां शतचन्द्रसमप्रभां वहनिशुद्धांशुकाधानां रत्नभूषणभूषिताम्। एषद्दास्य प्रसन्नास्यां भक्तानुग्रहकारिकां कस्तूरीबिन्दुमध्यस्थं सिन्दूरं भूषणं तथा अमूल्यरत्नचितकुण्डलोज्ज्वलभूषणं बिम्रतीकबरीभारं मालतीमाल्यशोभितां सहस्रदलपद्मस्थां स्वस्थां च सुमनोहरां शान्तां च श्रीहरेः कान्तां तां भजे जगतां प्रसूं। ध्यानेनानेन देवीन्द्रो ध्यात्वा लक्ष्मीं मनोहरां भक्त्या सम्पूज्य तस्यै च चोपचारास्तु षोडशं। स्तुत्वानेन स्तवेनैव वक्ष्यमाणेन वासवं नत्वा वरं गृहीत्वा च लविष्यसि च निर्वृतिं। स्तवनं शृणु देवेन्द्र महालक्ष्म्या सुखप्रदं। कथयामि सुगोप्यं च त्रिषु लोकेषु सुदुर्लभं। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमाः स्तोतुमीश्वराः। बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः। स्वेच्छामयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्मनसोपारां किं वाहं जगदम्बिके। परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्याधिदेवीं च सर्वासामपि सम्पदां। योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं। यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धन्यानां च विना मात्रा सुखं भवेत्। प्रसीद जगतां माता रक्षास्मानतिकातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गताः। नमः शक्तिस्वरूपायै जगन्मात्रे नमो नमः। ज्ञानदायै बुद्धिदायै सर्वदायै नमो नमः। हरिभक्तिप्रदायिन्यै मुक्तिदायै नमो नमः। सर्वज्ञायै सर्वदायै महालक्ष्म्यै नमो नमः। कुपुत्राः कुत्रचित् सन्ति न कुत्रापि कुमातरः। कुत्र माता पुत्रदोषं तं विहाय च गच्छति। स्तनन्धयेभ्य इव मे हे मातर देहि दर्शनं। कृपां कुरु कृपा सिन्धो त्वमस्मान् भक्तवत्सले। इत्येवं कथितं वत्सं पद्मायाश्च शुभावहं। सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम्। इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। इत्युक्त्वा श्रीहरिस्तं च तत्रैवान्तरधीयत। देवो जगाम क्षीरोदं सुरः सार्धं तदाज्ञया। श्रीगणेशाय नमः। नारद उवाच आविर्भूय हरिस्तस्मै किमस्तोत्रं कवचं ददौ। महालक्ष्म्याश्च लक्ष्मीशस्तन्मे ब्रूहि तपोधनं। नारायण उवाच पुष्करे च तपस्तप्त्वा वीरराम सुरेश्वरः आविर्बभूव तत्रैव क्लिष्टं दृष्ट्वा हरिः स्वयं। तमुवाच हृषीकेशो वरं वृणु यथेप्सितं। स च वव्रे वरं लक्ष्मी मीशस्तस्मै ददौ मुदा। वरं दत्त्वा हृषीकेशः प्रवक्तुमुपचक्रमे। हितं सत्यं च सारं च
परिणाम सुखावहम्। मधुसूदन उवाच गृहाण कवचं शक्रं सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं विष्टपे च जलप्लुते यद्धित्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुता यतः सर्वैश्वर्यप्रदास्यास्य कवचस्य ऋषिर्विधिः। पंक्तिश्छन्दश्च सा देवी स्वयं पद्मालया वरा सिद्धैश्वर्यसुखेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कंठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मीः कमला पातु लोचने केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसूर्गण्डयुग्मं स्कन्दं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ ह्रीं श्रीं पद्मलयायै स्वाहा वक्षः सदावतु। पातु श्रीर्मम कंकालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च विधिवत् कवचं धारयेत्तु यः कंठे वा दक्षिणे बाहो स सर्वविजयी भवेत्। महालक्ष्मीर्गृहं तस्य न जहाति कदाचन तस्यच्छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीं च समन्दधीः शतलक्षप्रजापेऽपि न मन्त्रः सिद्धिदायकः। नारायण उवाच दत्त्वा तस्मै च कवचं मन्त्रं वै षोडशाक्षरं सन्तुष्टश्च जगन्नाथो जगतां हितकारणम्। ॐ ह्रीं श्रीं क्लीं नमो महालक्ष्म्यै स्वाहा। ददौ तस्मै च कृपया चेन्द्राय च महामुने ध्यानं च सामवेदोक्तं गोपनीयं सुदुर्लभं सिद्धैर्मुनीन्द्रैर्दुर्प्राप्यं ध्रुवं सिद्धिप्रदं शुभं श्वेतचम्पकवर्णाभां शतचन्द्रसमप्रभां वहनिशुद्धांशुकाधानां रत्नभूषणभूषिताम्। एषद्धास्य प्रसन्नास्यां भक्तानुग्रहकारिकां कस्तूरीबिन्दुमध्यस्थं सिन्दूरं भूषणं तथा अमूल्यरत्नचितकुण्डलोज्ज्वलभूषणं बिम्रतीकबरीभारं मालतीमाल्यशोभितां सहस्रदलपद्मस्थां स्वस्थां च सुमनोहरां शान्तां च श्रीहरेः कान्तां तां भजे जगतां प्रसूं। ध्यानेनानेन देवीन्द्रो ध्यात्वा लक्ष्मीं मनोहरां भक्त्या सम्पूज्य तस्यै च चोपचारास्तु षोडशं स्तुत्वानेन स्तवेनैव वक्ष्यमाणेन वासवं नत्वा वरं गृहीत्वा च लविष्यसि च निर्वृतिं। स्तवनं शृणु देवीन्द्र महालक्ष्म्या सुखप्रदं कथयामि सुगोप्यं च त्रिषु लोकेषु सुदुर्लभम्। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमाः स्तोतुमीश्वराः बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छामयीं निराकारां भक्तानुग्रहविग्रहां
स्तौमि वाङ्मनसोः पारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्याधिदेवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धन्यानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मानति कातरान् वयं त्वच्चरणां भोजे प्रपन्नाः शरणं गताः नमः शक्तिस्वरूपायै जगन्मात्रे नमो नमः ज्ञानदायै बुद्धिदायै सर्वदायै नमो नमः हरिभक्तिप्रदायिन्यै मुक्तिदायै नमो नमः सर्वज्ञायै सर्वदायै महालक्ष्म्यै नमो नमः कुपुत्राः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धयेभ्य इव मे हे मातर देहि दर्शनं कृपां कुरु कृपा सिन्धो त्वमस्मान् भक्तवत्सले इत्येवं कथितं वत्सं पद्मायाश्च शुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन इत्युक्त्वा श्रीहरिस्तं च तत्रैवान्तरधीयत देवो जगाम क्षीरोदं सुरः सार्धं तदाज्ञया श्रीगणेशाय नमः। नारद उवाच आविर्भूय हरिस्तस्मै किमस्तोत्रं कवचं ददौ महालक्ष्म्याश्च लक्ष्मीशस्तन्मे ब्रूहि तपोधनं नारायण उवाच पुष्करे च तपस्तप्त्वा वीरराम सुरेश्वरः आविर्बभूव तत्रैव क्लिष्टं दृष्ट्वा हरिः स्वयं तमुवाच हृषीकेशो वरं वृणो यथेप्सितं स च वव्रे वरं लक्ष्मी मीशस्तस्मै ददौ मुदा वरं दत्त्वा हृषीकेशः प्रवक्तुमुपचक्रमे हितं सत्यं च सारं च परिणामसुखावहं मधुसूदन उवाच गृहाण कवचं शक्रं सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं विष्टपे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः बभूवुर्मनवः सर्वे सर्वैश्वर्ययुता यतः सर्वैश्वर्यप्रदास्यास्य कवचस्य ऋषिर्विधिः पंक्तिश्छन्दश्च सा देवी स्वयं पद्मालया वरा सिद्धैश्वर्यसुखेष्वेव विनियोगः प्रकीर्तितः यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत् मस्तकं पातु मे पद्मा कंठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मीः कमला पातु लोचने केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसूर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु ॐ ह्रीं श्रीं पद्मलयायै स्वाहा वक्षः सदावतु पातु श्रीर्मम कंकालं बाहुयुग्मं च ते नमः ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे संततं चिरम् ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम् ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वांगं पातु मे सदा ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः
इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहो स सर्वविजयी भवेत्। महालक्ष्मीर्गृहं तस्य न जहाति कदाचन तस्य च्छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीं च समन्दधीः शतलक्षप्रजापेऽपि न मन्त्रः सिद्धिदायकः। नारायण उवाच दत्त्वा तस्मै च कवचं मन्त्रं वै षोडशाक्षरं सन्तुष्टश्च जगन्नाथो जगतां हितकारणम्। ॐ ह्रीं श्रीं क्लीं नमो महालक्ष्म्यै स्वाहा। ददौ तस्मै च कृपया चेन्द्राय च महामुने ध्यानं च सामवेदोक्तं गोपनीयं सुदुर्लभं सिद्धैर्मुनीन्द्रैर्दुर्प्राप्यं ध्रुवं सिद्धिप्रदं शुभं श्वेतचम्पकवर्णाभां शतचन्द्रसमप्रभां वहनि शुद्धांशुकाधानां रत्नभूषणभूषिताम्। एष दास्य प्रसन्नास्यां भक्तानुग्रहकारिकां कस्तूरी बिन्दुमध्यस्थं सिन्दूरं भूषणं तथा अमूल्यरत्नचितकुण्डलोज्ज्वलभूषणं बिम्रते कबरे भारं मालती माल्यशोभितां सहस्रदलपद्मस्थां स्वस्थां च सुमनोहरां शान्तां च श्रीहरेः कान्तां तां भजे जगतां प्रसूं। ध्यानेनानेन देवीन्द्रो ध्यात्वा लक्ष्मीं मनोहरां भक्त्या सम्पूज्य तस्यै च चोपचारास्तु षोडशं स्तुत्वानेन स्तवेनैव वक्ष्यमाणेन वासवं नत्वा वरं गृहीत्वा च लविष्यसि च निर्वृतिं। स्तवनं शृणु देवीन्द्र महालक्ष्म्या सुखप्रदं कथयामि सुगोप्यं च त्रिषु लोकेषु सुदुर्लभं। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमाः स्तोतुमीश्वराः बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छामयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्मनसोपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्याधिदेवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनन्धन्यानां च विना मात्रा सुखं भवेत्। प्रसीद जगतां माता रक्षास्मानति कातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गताः। नमः शक्तिस्वरूपायै जगन्मात्रे नमो नमः ज्ञानदायै बुद्धिदायै सर्वदायै नमो नमः हरिभक्तिप्रदायिन्यै मुक्तिदायै नमो नमः सर्वज्ञायै सर्वदायै महालक्ष्म्यै नमो नमः। कुपुत्राः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धयेभ्य इव मे हे मातर देहि दर्शनं कृपां कुरु कृपा सिन्धो त्वमस्मान् भक्तवत्सले। इत्येवं कथितं वत्सं पद्मायाश्च शुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम्। इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। इत्युक्त्वा श्रीहरिस्तं च तत्रैवान्तरधीयत देवो जगाम क्षीरोदं
सुरः सार्धं तदाज्ञया